द्वितीय स्कंदः अथ षष्ठोऽध्यायः 6th chapter ब्रह्म उवाच वाचा वन्नेर्मुखं क्षेत्रं छन्दसां सप्तधातवः अव्यकव्यामृतानां जिह्वा सर्वरसस्य च सर्वासूनां च वायोश्च तन्नासे परमायने अश्विनोर्ओषधीनां च घ्राणो मोदः प्रमोदयोः रूपानां तेजसां चक्षुः दिवः सूर्यस्य च अक्षिणी कर्णो दिशां च तीर्थानां श्रोत्रम् आकाशशब्दयोः तद्गात्रं वस्तु साराणां सौभगस्य च भाजनम् स्वगस्य स्पर्शवायोश्च सर्ववेदस्य चैव हि रोमान्युद्भिज्य जातीनां यैर्वा यज्ञस्तु संभृतः केशस्मसृणखान्यस्य शिलालोहाभ्रविद्युताम् बाहवो लोकपालानां प्रायशः क्षेमकर्मणाम्
विक्रमो भूर्भुवस्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरेः चरण आस्पदम् अपां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसः शिष्ट उपस्तस्तु प्रजात्यानन्दनवृतेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाया निवृत्तेर्मृत्योः निरयस्य गुदस्मृतः पराभूतेरधर्मस्य तमसश्चापि पश्चिमः नाढ्यो नदनदीनां तु गोत्राणाम् अस्ति संहतिः अव्यक्तरस सिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसः हृदयं मनसः पदम् धर्मस्य मम तुभ्यं च कुमाराणा भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मा परायणम्
अहं भवान् भवश्चैव त इमे मुनयोऽग्रजाः सुरासुरनरा नागाः खगा मृगसरीसृपाः गन्धर्वाप्सरसो यक्षा रक्षो भूतगणो रगाः पशवः पितरः सिद्धा विद्याद्राश्चारणाद्रुमाः अन्ये च विविधा जीवा जलस्थलनभौकसः ग्रहर्क्षकेतवस्ताराः तडितस्तन इत्नवः सर्वं पुरुष एवेदं भूतं भव्यं भवच्च यत् तेनेदम् आवृतं विश्वं वितस्तिम् अधितिष्ठति स्वदेष्ट्यं प्रतपन् प्राणः बहिश्च प्रतपत्यसौ एवं विराजं प्रतपन् तपत्यन्तर्बहिः पुमान् सोमृतस्याभयस्येषो मत्यमन्नं यदत्यगात् महिमैष ततो ब्रह्मन् पुरुषस्य दुरत्ययः
पादेषु सर्वभूतानि पुंसस्थितिपदो विदुः अमृतं क्षेममभयं त्रिमूर्ध्नोधायि मूर्धसु पादाश्रयो बहिश्चासन् अप्रजानाम्य आश्रमाः अन्तः त्रिलोक्यास्त्वपरो गृहमेधो बृहद्व्रतः विचक्रमे विश्वं शासनानशने उभे यदा विद्या च पुरुषस्तु भयाश्रयः यस्मादण्डं विराजज्ञे भूतेन्द्रिय गुणात्मकः तद्द्रव्यमध्यगाद्विश्वं गोभिः सूर्य इवातपन् यदास्त्यनाभ्यानलिनाद् अहमासं महात्मनः नाविदं यज्ञसंभारान् पुरुषावयवादृते तेषु यज्ञस्य पशवः सवनस्पतयः कुशाः इदं च देवयजनं कालश्चोरुगुणान्वितः
वस्तूनि ओषधयः स्नेहात् रसलोह मृदो जलम् ऋचो यजुंषि समानि चातुर्होत्रं च सप्तम नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रमः कल्पः सङ्कल्पस्तन्त्रमेव च श्री हरये नमः।